व्यक्ताव्यक्तमिदं न किञ्चिद्भवते प्राक्प्राकृतप्रत्यये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयं नो मृत्युश्च तदामृतं च समभून् नाग्नो न रात्रे स्थितिः तत्रैकस्वमशिष्यता किल परानन्दप्रकाशात्मना कालकर्मगुणा च जीवनिवहाः विश्वं च कार्यं विभोः चिल्लीलारतिमेयुषी त्वयि तथा निर्नातनातामयुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च विपराधकालविगता वीक्षां शुश्रूक्षात्मिकां बिभ्राणे त्वयि चक्षुभे त्रिभुवनी भावाय माया स्वयं माया खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्या सहायक्रियां माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवाने भेदैस्तां प्रतिबिम्बतो विविशिवाने जीवोऽपि नैवापरः कालादिप्रतिबोधिता भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोदिपबलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधता आसाद्य वैकारिको भूयस्तैजसतामसौ इति भवन्ने आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृत दिशावार्ताख्यपाश्यस्विनो वह्नीन्द्राच्युतमित्रकान् विदुविदे श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलत् चित्ताख्यवृत्त्यन्वितं तच्छान्दत्करणं विभो तव बलात् सत्त्वां च देवासृजन् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनि त्वद्बलात् शब्दाद्योम ततः ससज्जितविभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोतचरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनादे आद्याद्यधर्मान्वितं भूतग्राममिदम् त्वमेव भगवन्ने प्राकाशयस्तामसात् ये ते भूतगणास्तथेन्द्रियगणाः देवाश्च जाता पृथग्निर्नोषे कुर्भुवनाण्डनिर्मितविदौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगता गुतगणः तत्त्वान्यमून्यान् विशन्ने चेष्टाशक्तिमुदीर्यतानि घटयन्ने हैरण्यमण्डं व्यदाह अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठसहस्रं समाः निर्बिन्दन्न कृता चतुर्दश जगद्रूपं विराडाह्वयं साहस्रैकरपादमूर्धनिवहैः निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात्।